श्रौद्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य लकारार्थप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे सप्तमः पाठः गतपाठः प्रवृत्तः अभूत्। अस्मिन् पाठे सर्वादौ अस्माभिः सम्भावने लनिति चेत् सिद्धा प्रयोगे इति सूत्रं पठितम्। अस्य सूत्रस्य अर्थः दृष्टः। अलमर्थः अत्र प्रौढिः सम्भावनम् अलम् इति च प्रथमया सप्तम्या च विपरिणम्यते। अतः सम्भावने अर्थे लिङ् स्यात्। तच्चेदसम्भावनम् अलमिति सिद्धा प्रयोगे सति इति। उदाहरणं दृष्टम्। अपि गिरिं शिरसा भिन्द्यात्। सिद्धा प्रयोगे किम् अलङ्कृष्णो हस्तिनं हनिष्यति। अत्र अलम् इत्येतस्य सिद्धप्रयोगः अस्ति एव। अलमिति सिद्धप्रयोगम् अस्ति एव। ततः अग्रे सूत्रम् अस्माभिः पठितं। विभाषाधातौ सम्भावनवचने यदि इति। प्रकृते पूर्वसूत्रस्थः विषयः अन्तर्भवति इत्युक्तं। नाम तत्सूत्रमत्र अनुवर्तते। ततः सम्भावने अर्थे धातौ उपपदे उक्ते अर्थे लिङ् वा स्यात्, न तु यच्छब्दे इति सूत्रस्य अर्थः दृष्टः। ततः उक्तं पूर्वेण नित्यं प्राप्ते वचनं सम्भावनायामपि उदाहरणमुक्तं। सम्भावयामि भुञ्जीत भोक्ष्यते वा भवान्। यदि किं सम्भावयामि यद् भुञ्जीयास्त्वं भुञ्जीथास्त्वम् इति। अत्र विकल्पो न भवति, परन्तु लिङ्गेव भवति इत्युक्तं। ततः अग्रिमं सूत्रम् अस्माभिः पठितं। हेतुहेतुमतोर्लिङ् इति। अस्य सूत्रस्य अर्थः दृष्टः। हेतुहेतुमतोः लिङ् विकल्पेन भवति इति भावः। हेतुभूते फलभूते वार्थे वर्तमानाद्धातोः वा लिङ् वा स्यात् इति सूत्रस्य अर्थः दृष्टः। उदाहरणं तु कृष्णं न मेच्छेत् सुखं यायात् पक्षे, नाम यस्मिन् पक्षे लिङ् न भवति तत्र लिटि कृष्णं नंस्यति चेत् सुखं यास्यति इति पठितं। ततः उक्तं भविष्यत्येवेष्यते इति। नाम अयं लिङ् भविष्यतः अर्थे एवेष्यते। नेह हन्ति इति पलायते। अत्र वर्तमानविवक्षा वर्तते इति कृत्वा प्रकृते वर्तमानकालः वर्तते इति कृत्वा प्रकृते लडेव भवति इति भावः। भविष्यतः अभावात् लिङ्गः अभावः च अत्र भवति इत्युक्तं। तदनन्तरं सूत्रं पठितम्। इच्छार्थेषु लिङ्लोटौ इति। तत्र इच्छार्थकधातुषु प्रयुज्यमानेषु लिङ्लोटौ स्तः इति सूत्रस्य अर्थः दृष्टः। अयं सर्वलकारापवादः भवति इत्युक्तम्। उदाहरणं दृष्टम्। इच्छामि भुञ्जीत भुङ्क्तां वा भवान् इति। ततः एवं कामये प्रार्थये इत्यादियोगे बोध्यम् इति च उक्तम्। ततः अत्र वार्तिकं पठितं। कामप्रवेदने इति वक्तव्यं। नेह इच्छन् करोति इति। ततः सूत्रं पठितं। लिङ् च समानकर्तृकेषु इच्छार्थेषु लिङ् स्यात् इति सूत्रस्य अर्थः दृष्टः। उदाहरणं च दृष्टं। भुञ्जीय इति इच्छति। अत्र क्रियाद्वयस्यापि समानः एव, नाम एकः एव कर्ता।
अतः लिङ् भवति भुञ्जीय इति। समानकर्तृकेषु इच्छार्थेषु इत्युक्तं खलु। अतः भुजधातोः प्रकृते लिङ् भवति इति भावः। एवं खलु। ततः गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। इच्छन् करोति इति। परं प्रति स्वाभिप्रायाविष्करणाभावान् लिङ्लोटाविति भावः। कामप्रवेदने कच्चिदिति सूत्रं तु प्रकरणादिना यत्र कामप्रवेदनं न त्विच्छार्थकम् उपपदमस्ति तद्विषयमिति बोध्यम्। इतः उत्तरसूत्रं समानकर्तृकेषु तुमनिति कृतधिकारे व्याख्यास्यते। लिङ् च समानकर्तृकेष्विति इच्छार्थेष्विति चानुवर्तते तदाह समानेत्यादि। भुञ्जीय इति इच्छति। अत्र भोक्तुरेव इषिकर्मत्वात् समानकर्तृकत्वं। भोक्तुः एव इषिकर्म एवं सत्यं। समानकर्तृकेषु इच्छार्थेषु इति लोटः निवृत्त्यर्थमिति इदं सूत्रं। क्रियाद्वत्तौ तु भविष्यति नित्यं लृङ् भूते चेत्यधिकारः सम्पूर्णः इति पठितम्। ततः अग्रे अयम् अस्माकं क्रमे अस्य लकारार्थप्रकरणस्य सप्तमः पाठः प्रवृत्तः अभूत्। ततः अग्रे इदानीं लकारार्थप्रकरणस्य अस्य अष्टमः पाठः आरब्धः भवति। व्याख्यात्रा कथितं खलु गतपङ्क्तौ किं क्रियाद्वत्तौ तु भविष्यति नित्यं लृङ् भूते चेत्यधिकारः सम्पूर्णः एवं खलु। इदानीं तत्र गत्वा पश्यन्तु। ओताप्योः इत्यस्य व्याख्यायां तत्र उक्तवान् खलु। उताप्योः समर्थयोर्लिङ् इत्यारभ्य इच्छार्थेभ्य विभाषा इत्यतः प्राक् भूते च इति पूर्वम् अधिकारसूत्रं प्रवर्तते इत्यर्थः। तत्र च ग्रहणसामर्थ्यात् तदेव लिङ्निमित्तौ लिङ्निमित्ते लिङ्क्रियादिपत्तौ इत्यपि भवति। अतः इतः अग्रे इदानीम् ओताप्योः इत्यादि विषयः नास्ति। सम्यक् सम्पूर्णः सः अधिकारः अत्र सम्पूर्णः इति भावः। अस्तु, इदानीम् अग्रिमं सूत्रमत्र द्रष्टव्यम्। व्याख्याता कथयति इच्छार्थेभ्यो, मूले पश्यामश्चेत् इच्छार्थेभ्यो विभाषा वर्तमाने इति अस्ति। अत्र इच्छार्थेभ्यः इति पञ्चम्यन्तं भवति। विभाषा इति प्रथमान्तं भवति। वर्तमाने इति सप्तम्यन्तं भवति। इच्छा अर्थः येषान्ते इच्छार्थाः तेभ्यः इच्छार्थेभ्यः इति विग्रहः। एवं खलु। कथयति लिङित्येवानुवर्तते। कुतः लिङ् च इत्यतः इति भावः। धातोः प्रत्ययः परश्च इत्यादिकं च सम्पद्यते। कथयति समानकर्तृकेषु इति तु निवृत्तं, नाम तस्य तु अत्र सम्बन्धः नास्ति, तस्य निवृत्तिः जाता व्याख्यानात्। कथयति तत्सूचयन् उदाहरति। परन्तु सूत्रस्य अर्थः ज्ञातः खलु। इच्छार्थेभ्यः धातुभ्यः तत्र वर्तमानकाले गम्यमाने विकल्पेन लिङ् प्रत्ययः भवति, पक्षे लडपि भवति इति भावः। सम्यक् इति सूत्रस्य अर्थः। इच्छेत् इच्छति इति मूलस्य इच्छेत् इच्छार्थकः धातुः अस्ति इषु इच्छायाम्। अतः इच्छेत् वर्तमाने लिङ्गपि भवति, इच्छति पक्षे लडपि भवति इति भावः। कामयेत
कामयते कमु इति धातुः कमुकान्तौ कान्तिरिच्छा इति खलु तत्र उच्यते। अतः अत्रापि वर्तमाने लिङ् भवति, पक्षे लडपि भवति इति भावः। सम्यक् व्याख्याता अग्रे कथयति। अस्मिन् सूत्रे तावानेव विशेषः। कस्मिन् सूत्रे? इच्छार्थेभ्यो विभाषा वर्तमाने इत्येतस्मिन् सूत्रे। अग्रे कथयति। विधिनिमन्त्रण इति भूधातौ व्याख्यातमपि सूत्रक्रमप्राप्तत्वात् स्मारितं। मूले विधिनिमन्त्रण कथं समग्रं सूत्रं? विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् इति लिङ् एवं खलु। तथा करोति एषः ग्रन्थकारः। नाम यत्र अष्टाध्याय्याः कस्यचित् प्रकरणस्य क्रमशः सूत्राणि उच्यमानानि सन्ति, तेषु सूत्रेषु किमपि सूत्रं प्रकरणान्तरे यदि व्याख्यातं भवति तर्हि तत्सूत्रस्य स्मरणं करोति, कारयति वा इति पूर्वं बहुत्र अस्माभिः दृष्टं। तत्र एकमेकम् उदाहरणमपि कथयन्नस्ति। मूले पश्यामः। विधौ यजेता लिङ् अस्ति, निमन्त्रणे इह भुञ्जीता भवान्, भुञ्जीता इति लिङ् अस्ति। आमन्त्रणे इहासीता आसीता इति लिङ् अस्ति। आस उपवेशने धातोः, भुञ्जीत इति भुजपालनाभ्यवहारयोः, यज् धातोः च यजेता। अधीष्टे मूले किमुक्तमग्रे? पुत्रम् अध्यापयेद् भवान्। अधीष्टार्थश्च पूर्वम् अस्माभिः पठितः, नाम स्मारणमिदं तावदेव। सम्प्रश्ने किं भो वेदम् अधीया उत तर्कम्? अत्र सम्प्रश्नः वर्तते। अत्र अग्रे प्रार्थने भो भोजनं लभेया, भो भोजनं लभेया इति प्रार्थना अस्ति अत्र। एवं खलु। विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङः एकमेकम् उदाहरणं प्रदत्तम्। अग्रे एवं लोट् व्याख्याता कथयति। लोट् च इति विद्यादिषु विहितः लोडप्येवम् उदाहर्तव्य इत्यर्थः। लोट् च इति पूर्वं पठितमेव अस्ति खलु। एवं खलु। अतः तत्र विधौ यजतां निमन्त्रणे इह भुङ्क्तां भवान्, आमन्त्रणे इह आसतां भवान्, इह आसताम्, अधीष्टे पुत्रम् अध्यापयतु भवान्, सम्प्रश्ने किं भो भवान्, किं भो वेदम् अधीयै उत तर्कम्। अग्रे प्रार्थने भो भोजनं लभै लोट् खलु इति यद्यपि मूले न दत्तानि मया उक्तानि तावदेव। अस्तु इति सूत्रद्वयं प्राक् पठितं स्मारितम्। इदानीम् अग्रिमं सूत्रमत्र पठ्यते। व्याख्याता कथयति प्रैषादिसर्गा। मूले सूत्रमस्ति प्रैषादिसर्गप्राप्तकालेषु कृत्याश्च इति। सूत्रे प्रैषादिसर्गप्राप्तकालेषु इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः बहुवचनान्तं भवति। कृत्याः इति प्रथमाविभक्तेः बहुवचनान्तं भवति। च इति अव्ययपदं भवति। एवं खलु। तत्र प्रैषश्च अतिसर्गश्च प्राप्तकालश्च प्रैषादिसर्गप्राप्तकालाः। तेषु प्रैषादिसर्गप्राप्तकालेषु इतरेतरयोगद्वन्द्वः। प्राप्तकालेषु इत्यत्रापि विग्रहः। प्राप्तश्चासौ कालः प्राप्तकालः
नाम प्राप्तका नाम प्रैषादि इति प्रथमपदे प्राप्तकाल इति अन्तिमं यत् पदं तत्रापि विग्रहः प्राप्तश्चासु कालः कर्मधारे एवं खलु व्याख्यातः लोट् च मूले पश्यन्तु लोट् च इत्युक्तं तर्हि व्याख्याता लोट् चेति पूर्वसूत्रोपात्तो लोट् चकारात् समुच्चीयते एवं खलु कोऽर्थः कृत्यसंज्ञकाः प्रत्ययाः वक्ष्यमाणाः नाम वक्ष्यन्ते कृदधिकारे के कृत्यप्रत्ययाः कृदतिं कृत्याः वक्ष्यमाणाः कृत्यसंज्ञकाः प्रत्ययाः वक्ष्यमाणाः लोट् च प्रैषादिषु भवन्ति इत्यर्थः एवं खलु विधिः प्रेरणम् इत्यादीनाम् अर्थः प्रैषः भवति अतः तत्र उच्यते मूले प्रैषो विधिः तत्र व्याख्याता कथयति प्रैषे अतिसर्गे च कृत्यप्रत्ययम् उदाहरति अतिसर्गोऽपि अस्ति खलु कः नाम अतिसर्गः इति तु अग्रे वक्ष्यते कामचारानुज्ञा न उदाहरणात् पूर्वमेव उक्तं वर्तते व्याख्यातु साक्षात् उदाहरणं प्रति गतः प्रैषः इत्यस्य अर्थः उक्तः विधिः अतिसर्गः कामचारानुज्ञा कामचारं नाम यथेष्टाचारं कर्तुम् अनुज्ञास्वीकारः प्राप्तकालस्तु स्पष्टः एव प्राप्तश्चासौ कालश्च प्राप्तकालः एवं खलु व्याख्याते प्रैषे अतिसर्गे च कृत्यप्रत्ययम् उदाहरति प्रैषार्थः ज्ञातः अतिसर्गोऽपि अर्थः ज्ञातः कृत्यप्रत्ययान्तम् उदाहरति भवता यष्टव्यम् यष्टव्यमिति विधिः अथवा प्रेरणादिकम् अत्र अस्ति अपि च यष्टव्यं क्षन्तव्य कामचारानुज्ञा अपि अत्र वर्तते भवता यष्टव्यं नाम कामचारस्य अनुज्ञार्थोऽपि अत्र वर्तते आज्ञा नाम प्रार्थनया आज्ञायाः स्वीकारः अनुज्ञा इत्युच्यते अथवा केनचित् प्रार्थे सति अस्माभिः तस्य कृते आज्ञा दीयते इति सा अनुज्ञा इत्युच्यते इतोपि विस्तरेण अर्थाः कोशेषु द्रष्टव्यः एवं खलु व्याख्याता कथयति भावे तव्यप्रत्ययः एवं खलु तदा भावकर्मणोः तयोरेव कृत्यक्तखलर्थः तयोः नाम भावकर्मणोरेव कृत्यक्तखलर्थाः तर्हि धातुः अकर्मकः कश्चित् भावे भवति सकर्मकः भवति चेत् कर्मणि भवन्ति के कृत्याः कृत्येषु तव्यत् इति एकः प्रत्ययः वर्तते अन्यान् तु वयम् अग्रे प्रकरणे नाम कृत्प्रकरणे विस्तरेण पठिष्यामः एव सम्यक् अग्रे कथयति लोटुमुदाहरति तर्हि प्राप्तकालार्थे भवता यष्टव्यमिति न युज्येत वा प्रायः न स्यात् अत एव व्याख्यात्रा किमुक्तं प्रैषे अतिसर्गे च कृत्यप्रत्ययमुदाहरति भवतु पश्यामः लोटमुदाहरति भवान् यजतामिति एवं खलु भवान् यजतां नाम तदेव त्रयोऽपि अर्थाः ग्राह्याः वस्तुतः प्रैषार्थः अतिसर्गार्थः प्राप्तकालार्थः वा अधुना कालः प्राप्तः वर्तते यजनस्य अतः भवता यागः कर्तव्यः इति भावः एवं खलु अग्रे कथयति विशेषः अस्ति पश्यामः ननु चकारेण लोटः अनुकर्षणं व्यर्थं लोट अनुकृष्यते खलु कुतः व्यर्थं कथयति प्रैषस्य विधिरूपतया अतिसर्गस्य आमन्त्रणरूपतया च लोट् च इत्यनेन एव सिद्धेः
अतः लोटः ग्रहणमत्र कुतः कथयति इत्यतः आह चकारेणेति मूलप्रश्नः चकारेण लोटः अनुकर्षणं प्राप्तकालार्थम् ओह तथा वा लोटः प्राप्तकालार्थे अपि लोट् भवतु तदर्थं प्रकृते लोटः अनुकर्षणं भवति अन्यथा प्रैषे अतिसर्गे वा लोट् चैत्यनेनैव सिद्ध्यति भावः कथयति प्राप्तकाले यथा गुरुणा भोक्तव्यं तत्र प्राप्तकाले कृत्यान्तम् इदम् उदाहरति गुरोः भोजनस्य समयः सन्नद्धः वर्तते इति भावः गुरुर्भुञ्जीत इति लिङ् तत्तु विधिनिमन्त्रणामन्त्रण इत्यनेनैव सिद्ध्येत् भोजनं प्राप्तावसरम् इत्यर्थः अवसरम् नाम कालविशेषः एव विवक्षितः नाम इदानीं भोजनस्य कालः उपस्थितः वर्तते इति भावः अग्रे कथयति प्राप्तकाले च कृत्याश्च इत्युक्तौ तु निमन्त्रणादिष्वपि कृत्याः स्युः नाम यदि एवं सूत्रं क्रियेत किं प्राप्तकाले च कृत्याश्च तर्हि निमन्त्रणादिष्वपि कृत्यप्रत्ययाः स्युः निमन्त्रणादिषु नापेक्षिताः इति कृत्वा प्राप्तकालग्रहणं सूत्रे कृतमिति भावः अतः प्रैषादिग्रहणम् अत्र विशेषेण कृतं वर्तते प्रैषः अपि च अतिसर्ग प्राप्तकाल इत्यादीनां ग्रहणं प्रकृते कृतं वर्तते इति भावः नाम विधिनिमन्त्रणादिना एव सर्वं सिद्ध्यति इति न शङ्कनीयं सूत्रस्य प्रयोजनानि सन्ति इति भावः एवं खलु इति एतत् सूत्रगतः विशेषः अत्र भवति इदानीम् अग्रिमं सूत्रं वयं पठामः अग्रे सूत्रं भवति लिङ्चोर्ध्वमौहूर्तिके द्वितीये पादे पूर्वमिदं सूत्रं पठितमासीत् भवन्तः स्मरेयुः क्षन्तव्य तृतीयपादे अस्मिन्नेव पादे परन्तु नवमं सूत्रमिदं पठितम् आसीत् तत्र ऊर्ध्वमौहूर्तिकशब्दविषये विचारः प्रवृत्तः आसीत् ऊर्ध्वं मुहूर्तात् भवः ऊर्ध्वमौहूर्तिकः निपातनात् समासः उत्तरपदवृद्धिश्च इत्युक्तम् सः सर्वोऽपि ऊर्ध्वमौहूर्तिकति शब्दसिद्धिविषयकः विचारः अत्रापि भवति लिङ् इति प्रथमान्तं भवति च इति अव्ययपदं भवति ऊर्ध्वमौहूर्तिके इति सप्तम्यन्तं पदं भवति व्याख्याता कथयति लोडर्थलक्षणे च इत्युत्तरम् एवं जातीयकमेव सूत्रं नाम एतादृशमेव समानं सूत्रं पूर्वं पठितं लोडर्थलक्षणे च एतदनन्तरं नाम इति सूत्रानन्तरं तदति लिङ् लड् लुड् लृड् विधायकं प्राक् पठितम् एवं खलु तत्र ऊर्ध्वमौहूर्तिकशब्दो व्याख्यातः स च मया अधुनैव स्मारितः अपि एवं खलु कथयति अग्रे सूत्रार्थः विचारयिष्यते प्रकृते प्रैषादिसर्गप्राप्तकालेषु कृत्याश्च इत्यतः प्रैषादिसर्गप्राप्तकालेषु कृत्याः इति अनुवर्तते धातोः प्रत्ययः परश्च इति च अत्र सम्बध्यते सम्यक् अग्रे कथयति व्याख्याता प्रैषादय इति मूले प्रैषादयो अनुवर्तन्ते अस्तु तर्हि सूत्रस्य अर्थः कः तद् मुहूर्तात् ऊर्ध्वकालार्थे गम्यमाने धातोः कालार्थे मुहूर्तात् ऊर्ध्वकाले प्रैषादिसर्गप्राप्तकालेषु अर्थेषु गम्यमानेषु धातोः लिङ् अपि च लट् भवति एवं खलु लडपि भवति वा इति द्रष्टव्यं व्याख्यातारं पश्यामः
कथयति। तथा च मुहूर्तात् सूत्रार्थमेव कथनस्य मुहूर्तात् उपरितनकालके धात्वर्थे विद्यमानात् धातोः प्रैषादिसर्गप्राप्तकालेषु लिङ् च स्यात् लोट् कृत्याश्च इति। एवमेव लट् इति न लोट्, एवं खलु। अपि च कृत्याः अपि भवन्ति इति भावः। सम्यक् व्याख्यातः क्रमेण लिङ्गादीन् उदाहरति। मुहूर्तात् ऊर्ध्वं यजेत यजतां यष्टव्यम् अस्ति खलु मूले। मुहूर्तात् ऊर्ध्वं यजेत यजतां यजेत इति तद् प्रैषादयः अर्थाः सर्वे सम्पद्यन्ते। यजेत लिङ्, यजतां लोट्, यष्टव्यं कृत्यं कृत्यप्रत्ययान्तम्। एवं खलु। ततः व्याख्याता कथयति अत्र प्राप्तकाले अप्राप्तस्य लिङः विधिः। विध्यादिसूत्रे लिङ्विधौ प्राप्तकालस्य ग्रहणाभावात्। प्रैषादिसर्गयोस्तु विध्यादिसूत्रेण एव लिङ् सिद्ध्यति। अतश्चकारेण तेषामपि विधिरिति ज्ञेयं। नाम लिङ्चोर्ध्वमुहूर्तये तत्र चकारग्रहणविषयः, चकारग्रहणप्रयोजनम् उच्यमानमस्ति इति भावः। एवं खलु। इति एतावान् विशेषः लिङ्चोर्ध्वमौहूर्तिके इति सूत्रगतः वर्तते। इदानीम् अग्रिमं सूत्रम् अत्र वयं पठामः। तत्र सूत्रमस्ति अग्रिमं स्मे लोट् इति। एवं खलु। तत्र स्मे इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। लोट् इति तु प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। प्रकृते तदेव ऊर्ध्वमौहूर्तिके प्रैषादिसर्गप्राप्तकालेषु धातोः प्रत्ययपरश्चेति अनुवर्तते। अतएव कथयति पूर्वसूत्रे इति मूले पश्यन्तु। पूर्वसूत्रविषये तर्हि पूर्वसूत्रे अपि अनुवृत्त्या यः यः विषयः सम्पद्यते सः सर्वो विषयः अत्र सम्पद्यते इति भावः। ऊर्ध्वमौहूर्तिके इति व्याख्याता कथयति। तथा च मुहूर्तात् उपरितनकाले प्रैषादिसर्गप्राप्तकालेषु लोडेव स्यात्, न तु लिङ् कृत्याश्च। तदाह लिङः कृत्यानां चापवाद इति। लिङः कृत्यानां च अपवादः वर्तते इति भावः। एवं खलु। इति परन्तु व्यत्यासः कः तर्हि? स्म इत्येतस्य व्यत्यासाधिक्यं प्रकृते वर्तते। एवं खलु। प्रकृते स्म इत्यनेन भूतार्थः तु न मन्तव्यः। एतादृशप्रसङ्गे स्म इति इत्यनेन तदेव प्रैषाद्यर्थः एव अत्र द्योतितः भवति। एवं खलु। उदाहरणं पश्यामः। ऊर्ध्वं मुहूर्ताद्यजतां स्म। एवं खलु। नाम मुहूर्तात् ऊर्ध्वकाले यजनं कर्तव्यम् इति भावः। अतः स्म योगे लोट् अपि भवति। लट् स्मे इति तु पूर्वं भूतानद्यतन इत्यादिषु पठितं खलु।
प्रकृते स्म इति योगे लोट् अपि भवति, स्मे उपपदे सति लोड् अपि भवति, परन्तु अर्थेषु व्यत्यासः वर्तते, भूताद्यर्थः नास्ति। तर्हि एतेन ज्ञायते स्म इति भूतार्थे एव प्रयुज्यते इति नास्ति। प्रैषादिद्योतकः अपि भवति लकारान्तरविधानसामर्थ्यात्। एवं खलु। इति कश्चन विशेषः अत्र वर्तते। अग्रे सूत्रं पश्यामः। अग्रिमं सूत्रं भवति अधीष्टे च इति। एवं खलु। तत्र अधीष्टे इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। च इति तु अव्ययपदं भवति। एवं खलु। तत्र व्याख्याता कथयति लोट् स्यादिति। स्मे लोट् इत्येतस्य अनुवर्तनं भवति अत्र, अतः तत्र तत्सूत्रस्थः विषयः अत्रापि सम्पद्यते। मूले उक्तं खलु स्मे उपपदे अधीष्टे लोट् स्यात् इति। व्याख्याता कथयति अधीष्टे विहितस्य लिङ्गोपपादः, विधिमन्त्रणामन्त्रणाधीष्ट इत्यनेन इति भावः। अधीष्टं सत्कारपूर्वको व्यापारित्युक्तं त्वं स्म अध्यापय इति गुरुं प्रति उक्तिः। मूले त्वं स्म अध्यापय अधीष्टार्थः अत्र वर्तते। तर्हि पश्यन्तु, स्मयोगे अधीष्टार्थः अपि गम्यते। कथयति स्मे लोडधीष्टे च इत्येकसूत्रत्वेन सिद्धे योगविभागस्तु ऊर्ध्वमौहूर्तिक इत्यनुवृत्तिनिवृत्त्यर्थः। नाम ऊर्ध्वमौहूर्तिक इत्यस्य अनुवर्तनम् अधीष्टार्थे न भवेत्। एतदर्थम् एकमेव सूत्रं न कृतम्। एवं खलु। इति विशेषः एतत् सूत्रे भवति। अग्रे कथयति व्याख्याता कालसमयवेलासु तुमुन् इत्युत्तरसूत्रं तु कृदधिकारे व्याख्यास्यते। अष्टाध्याय्याम् अधीष्टे च एतदनन्तरं कालसमयवेलासु तुमुन् इत्यस्ति, परन्तु तत्तु अग्रे व्याख्यास्यते इति भावः। सद्यः न व्याख्यायते इति। तुमुन् इति कृतासम्बन्धः। अतः अग्रिमं सूत्रम् इदानीमत्र पठ्यमानं वर्तते। सूत्रं च वर्तते लिङ् यदि इति। लिङ् इति प्रथमान्तं भवति, यदि इति च यद् इति दकारान्तस्य सप्तमी विभक्तेः एकवचनान्तं भवति। समीचीनम्। तत्र प्रकृतसूत्रं प्रति व्याख्याता कथयति कालसमयवेलासु इत्यनुवर्तते। कुतः कालसमयवेलासु तुमुन् इत्यस्मात् इति भावः। एवं खलु। कालसमयवेलासु इत्यनु अस्तु कथयति सर्वलकारापवादः तुमुनपवादश्च। मूले सूत्रार्थः उक्तः खलु यच्छब्दे उपपदे कालसमयवेलासु च लिङ् स्यात्। एवं खलु। कालः, समयः, वेला एते शब्दाः यदि प्रयुक्ताः भवन्ति वाक्ये अथवा एतेषु शब्देषु उपपदेषु, अपि च यद् इत्यपि उपपदं भवति। एषु त्रिषु कालसमयवेलासु त्रिषु कश्चन एकः
अपि च यद् इत्यपि यदि तत्र भवति तदा लिङ् स्यात्। यच्छब्दे उपपदे कालसमयवेलासु च, नाम कालसमयवेलासु उपपदेषु च, कालसमयवेलासु इति एतेषु उपपदेषु च, अथवा कालसमयवेलाः, कालः समयः वेला इत्येतेषु उपपदेषु च लिङ् भवति। मूले उदाहरणं खलु, कालः समयः वेला वा यद्भुञ्जीता भवान्, व्याख्याता कथयति भुञ्जीता भवान् यत् तस्य कालः समयवेला वा इत्यन्वये, नाम भवान् भोजनं कुर्यात् इत्येतदर्थं भवतः भोजनस्य कालः समयः वेला वा अधुना अस्ति, समानः एव अर्थः। एवं खलु इति एतावान् विशेषः एतत् सूत्रगतः भवति। ततः अग्रे पश्यामः। अग्रे सूत्रं वर्तते अर्हे कृत्यतृचश्च इति। सम्यक्। अर्हे इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। कृत्यतृचः इति प्रथमा विभक्तेः बहुवचनान्तं भवति। च इति अव्ययपदं भवति। कृत्याश्च त्रिच च, कृत्यतृचः इतरेतरयोगद्वन्द्वः भवति। अतः प्रथमा विभक्तेः बहुवचनान्तमिदं। सम्यक्। व्याख्याता कथयति चाल्लिङ्, कुतः लिङ् यदि इत्यतः वा? व्याख्याता कथयति चाल्लिङ् इति मूले उक्तं चाल्लिङ् नाम तर्हि अर्थः कः? नाम अर्हे, अर्हे अर्हः नाम योग्यः, अर्हे वक्तव्ये अथवा अर्हे कर्तरि गम्यमाने धातोः कृत्य संज्ञकः प्रत्ययः त्रिच् प्रत्ययः अपि च लिङ् प्रत्ययः, लिङ् लकारो वा भवति इति भावः। तदेव व्याख्याता कथयन्नस्ति सूत्रार्थं योग्ये कर्तरिगम्ये कृताः कृत्याः त्रिच लिङ् चेत्यर्थः इति सूत्रस्य अर्थो भवति। उदाहरणं त्वं कन्यां वहेः, कथयति कन्याविवाहस्य योग्यः इत्यर्थः कः? त्वं कर्ता, अर्हः इति। अतः तत्रापि लिङ् भवति इति भावः। एवमेव सन्दर्भेषु सन्दर्भान्तरेषु अपि योग्यतया लिङः प्रयोगः कर्तुं शक्यः इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पठामः। शकिलिङ् च इत्यस्ति। शकि इति सप्तमी विभक्तेः एकवचनं, शक् इत्येतस्य लिङ् प्रथमान्तं च इति अव्ययं भवति। परन्तु गतसूत्रे त्वं कन्या वहेः इत्यत्र कृत्यप्रत्ययः यदि स्यात् तर्हि तु त्वम् इति न स्यात्, त्वया कन्या वोढव्या इति स्यात्। वः धातुः कृतश्चेत् त्वं कन्यायाः वोढः इति स्यात्। तानि उदाहरणानि, नाम कृत्यान्तानि त्रिजन्तानि च उदाहरणानि कदाचित् कृतप्रकरणे कृत्यप्रकरणे च उदाह्रियेरन्। अस्तु, वयम् अग्रिमं सूत्रम् आरब्धवन्तः स्मः। शकिलिङ् च तत्र व्याख्याता इति शक् इति भावे क्विबन्तं, भावे क्विप् वर्तते। शक्नोति इति शक्, शक्नोति इति शक् न, शक्तिः एव शक्, तदेव कथ्यते। भावे क्विबन्तादेव अयमर्थः लभ्यते।
कः अर्थः? शक्तौ गम्यमानायाम् इत्यर्थः। मूले उक्तं खलु शक्तौ लिङ् स्यात्। शक् अर्थात् शक्तिः। अत्र शक् धातोः भावे क्विबन्तः अयं प्रयोगः। शक्षकौ शकः एवं रूपाणि स्युः। तस्य सप्तमीविभक्तेः एकवचनमिदं। शकी अर्थात् शक्तौ, शक्तौ गम्यमानायां लिङ् स्यात्। चात्कृत्याः, चकारात् गतसूत्रात् कृत्याः अपि स्वीक्रियन्ते इति भावः। त्रिच् तु न स्वीक्रियते, अन्यथा तदपि वदति स्म। अस्तु, उदाह्रियते। भारं त्वं वहेः, वोढुं शक्त इत्यर्थः। एवं खलु। कृत्यः यदि स्यात् तर्हि तु भारः त्वया वोढव्यः इति स्यात् वा इति चिन्तयामि। अस्तु, इति एतावानेव विशेषः एतत् सूत्रगतः भवति। अष्टाध्याय्याम् इतः परं सूत्रं भवति माङि लुङ्। एवं खलु। तत्र कथयति व्याख्याता माङिनुङ् इति व्याख्यातमपि क्रमप्राप्तं विशेषविवक्षया पुनः स्मार्यते। विशेषः कश्चन विवक्षितः पुनः अत्र माङिनुङ् इति स्मार्यमाणः वर्तते। माङि उपपदे धातोः लुङ् भवति इति पूर्वं पठितं खलु। भूधातोः निरूपणावसरे पठितम्। एवं खलु। माकार्षीः उदाहरणं दत्तं। तत्र नमाङ्योगे अडाटौ न भवतः। एवं खलु। व्याख्याते ननु सर्वलकारापवादोऽयमित्युक्तम्। एवं सति मा भवतु, मा भविष्यति इति कथम् इत्याशङ्कते। कथमिति मूले कथं मा भवतु मा भविष्यति इति परिहरति। नायं माङ् इति मूले उक्तं। नायं माङ्, किन्तु मा शब्दः माङ् इति नास्ति अयं, मा इति शब्दः वर्तते। ङित् भिन्नः शब्दः वर्तते। कथयति ङकारानुबन्धविनिर्मुक्तस्यापि अव्ययेषु पाठादिति भावः। ङिदेव अव्ययेषु अस्ति इति न, ङिदनुबन्धरहितः अपि मा अव्ययेषु वर्तते इति भावः। अग्रे अस्ति न च मा शब्दमादाय मा भवत्वित्यादिप्रयोगसत्त्वे माङिनुङ् इति व्यर्थमेति वाच्यं तथा न वक्तव्यं। कुतः? सर्वलकारविषये नमाङ्योगे इत्यडाढ्रहितलुङ् प्रयोगार्थं तदावश्यकत्वात् ङिदपि अपेक्षितः। कुतः? माङः योगे अट् आट् वा न स्यात् इत्येतदर्थम्। आकार्षीः अन्यथा मा अकार्षीः इति भवति स्म। एवं खलु। अतः उभयोः प्रयोजनं वर्तते। माङः ङितः अपि प्रयोजनं वर्तते, ङिद्रहितस्य मा इत्येतस्यापि प्रयोजनं वर्तते एव इति भावः। तच्च मूले उक्तं नायं मां, किन्तु मा शब्दः। अस्तु, इति एतावान् विशेषः एतत् सूत्रगतो भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रम् अस्ति व्याख्यातः धातुसम्बन्धे। मूले पश्यामश्चेत् धातुसम्बन्धे प्रत्ययाः इत्यस्ति। धातूनां सम्बन्धः धातुसम्बन्धः। धातुशब्देन अत्र धात्वर्थः विवक्षितः वर्तते, अग्रे वक्ष्यते। धातूनां सम्बन्धः धातुसम्बन्धः षष्ठी तत्पुरुषसमासः। धातोः प्रत्ययः परश्च इत्यादिकं सर्वम् अनुवर्तते। किञ्च एतेनैव वयं तृतीयाध्यायस्य चतुर्थे पादे प्रविष्टाः स्मः। तस्य प्रथमम् इदं सूत्रं भवति। सम्यक्। प्रत्ययाः इति प्रथमान्तं पदं सूत्रे भवति। अत्र किञ्चित् विचारः सुदीर्घः प्रवर्त्स्यति अग्रे, अतः जागरूकतया एकैकोऽपि विषयः श्रोतव्यः, अवधारणीयो वा। व्याख्याता कथयति धातुशब्देन धात्वर्थो लक्ष्यते। एवं खलु।
धातोः सम्बन्धः इति विग्रहः अथवा धातूनां सम्बन्धः इत्यपि विग्रहः यः उक्तः सोऽपि शक्यः। ततः अग्रे कथयति व्याख्याता सम्बन्धस्य द्विनिष्ठत्वात्। सम्बन्धचर्चा यत्र भवति तत्र द्वयोः अपेक्षा भवति। सम्बन्धः द्विनिष्ठः भवति सर्वदापि, द्वयोः कयोश्चित् अवरतः सम्बन्धः भवति इति भावः। अधिकेषु अपि भवितुमर्हति, अवरतः द्वौ तु अपेक्षितौ एव। कथयति तथा च धात्वर्थयोः सम्बन्धे सति प्रत्ययाः स्युः इति लब्धम्। केन? धातुसम्बन्धे प्रत्ययाः इत्यनेन। कथयति कस्मिन्नर्थे इत्याकाङ्क्षायां काले इति गम्यते। कथं? वर्तमाने लट् इत्यारभ्य विशेष्वेव प्रत्ययविधिदर्शनात्। नाम कालार्थः कथं लभ्यते अत्र तस्य युक्तिः प्रतिपाद्यमाना वर्तते। कथयति तत्र तत्तत् विधिभिरेव तत्तत् कालविशेषे प्रत्ययसिद्धेः ततः अन्यस्मिन् काले इति गम्यते। तदाह धात्वर्थानाम् इत्यादिना मूले पश्यन्तु। धात्वर्थानां सम्बन्धे यत्र काले प्रत्ययाः उक्ताः ततः अन्यत्रापि स्युः। नाम यत्र काले प्रत्ययाः उक्ताः तद्भिन्नकाले अन्यत्रापि प्रत्ययाः स्युः इति अर्थः। एवं खलु धात्वर्थानाम् कथयति धात्वर्थानाम् इत्यादिना कथयति धात्वर्थयोः इत्यर्थः। नाम एकस्मिन् समये तत्र द्वयोः धात्वर्थयोः प्रसङ्गः भविष्यति उदाहरणेषु। एवमेव तत्तद् उदाहरणेषु एवं द्वौ धात्वर्थौ यदा गृहीष्यते तदा बहवः धात्वर्थाः तत्र वक्तुं शक्यन्ते, नाम सूत्रार्थकथनपरतया। तदेव व्याख्याता अग्रे कथयति उदाहरणबहुत्वाभिप्रायं बहुवचनं। नाम एवं बहूनि उदाहरणानि भवितुमर्हन्ति, अतः धात्वर्थानाम् इत्युक्तं। धात्वर्थानां सम्बन्धे यत्र काले प्रत्ययाः उक्ताः ततः अन्यत्रापि प्रत्ययाः स्युः इत्युक्तम् इति उच्यमानम् अस्ति इति भावः। एवं खलु व्याख्याता कथयति वर्तमानसामीप्ये वर्तमानवद्वा इत्यादि सूत्रे यत्र कारणम् इतोपि सरलतया अथवा विवरणेन बोधयन् अस्ति अस्मान् ग्रन्थकारः। वर्तमानसामीप्ये वर्तमानवद्वा इत्यादि सूत्रे यत्र काले ये प्रत्ययाः उक्ताः वर्तमानसामीप्ये काले वर्तमानवत् प्रत्ययाः भवन्ति इत्युक्तं खलु तत्र। इत्यादि आदिसूत्रेण अन्यानि अपि सूत्राणि तत्र ग्राह्याणि। ते धात्वर्थयोः सम्बन्धे गम्ये ततः अन्यस्मिन्नपि काले स्युः। वर्तमानवद्वा वर्तमानसामीप्ये काले वर्तमानवत् भवति प्रत्ययः इत्युक्तम् इति चेत् ततः अन्यस्मिन् अन्यः कालः यदि अस्ति तदापि भवति, परन्तु धात्वर्थयोः कयोश्चित् सम्बन्धः गम्यमानः स्यात्। उदाहरणे तत् स्फुटी भविष्यति विषयः। व्याख्याता सद्यः मूले वक्ष्यमाणम् उदाहरणम् आदौ एव कथयन् अस्ति। पश्यन्तु तथा च वसन्ददर्श इत्यत्र लडादेशः शत्रुप्रत्ययः भूतकाले इति सिद्धं भवति। वसन्ददर्श प्रायः किरातार्जुनीयप्रयोगो वा कस्यचित् कविप्रयोगः अस्ति। किरातार्जुनीयप्रयोगः एव अस्ति इति चिन्तयामि। वसन्ददर्श ददर्श इति तु भूतं द्योतयति। वसन् इति लटः स्थाने शत्रुप्रत्ययः विधीयते, लट् वर्तमाने भवति। एवं खलु। तर्हि कथं प्रकृते वसन् इति प्रत्ययः, नाम भूतात् भिन्नार्थे वसन् प्रत्ययः कथं?
कथयति तथा च वसन्तदर्श इत्यत्र लडादेशः शत्रुप्रत्ययः भूतकाले नाम शत्रुप्रत्ययः भूतकाले इति सिद्धं भवति। तत्र वसन् तत्र लडादेशः शत्रु इति यः वर्तते सः वर्तमाने इति न भूतकाले एव अस्ति। कुतः उक्तं खलु धात्वर्थानां सम्बन्धे अत्र द्वयोः धात्वर्थयोः कश्चन सम्बन्धः वर्तते। सम्बन्धश्च प्रकरणादिना ज्ञेयः। यत्र काले प्रत्ययाः उक्ताः शत्रुप्रत्ययः उक्ताः वसधातोः लटशत्रुषा न चापप्रथमासमानाधिकरणे ततः अन्यत्रापि स्युः नाम प्रकृति अन्यत्र नाम भूतकाले अपि भवति नाम वर्तमानकालात् अन्यः कालः यः तस्मिन् काले अपि अत्र शत्रुप्रत्ययः सिद्ध्यति इति भावः। एवं खलु इति अस्माकं पाठकानां सौकर्यं भवतु अध्येतॄणां सौकर्यं भवतु इत्यर्थं किञ्चित् उदाहरणम् अत्र उक्तवान्। अग्रे विचाराः सन्ति अत्र उदाहरणं प्रति प्राप्तेः पूर्वम् अत्र किञ्चित् इतो पूर्वपक्षः तस्य समाधानं च द्रष्टव्यं वर्तते। अग्रे कथयति ननु वसन्तदर्श इत्यत्र भूते लडिव वर्तमाने लिट् इत्यपि स्यात्। एवं खलु कथमुच्यते यत् प्रकृते लडादेशः शत्रुप्रत्ययः भूतकाले भवति इति ददर्श इति लिटं दृष्ट्वा लिट् भूते भवति इति कृत्वा वर्तमाने यः लट् विहितः तस्य स्थाने शत्रुप्रत्ययः सः शत्रुप्रत्ययः भूते भवति इति ददर्श इति क्रियां दृष्ट्वा उच्यते। धातुसम्बन्धविशेषः नाम धात्वर्थसम्बन्धविशेषम् आदाय उच्यते। वसधातोः एकः अर्थः दृढधातोः एकः अर्थः। तर्हि एतेनैव क्रमेण किमर्थमुच्यते विपरीतमपि अत्र वक्तुं शक्यते खलु। वसधातोः लटः स्थाने शत्रुप्रत्ययः वर्तमाने अतः धातुसम्बन्धः प्रकृते वर्तते स च प्रकरणादिना यः धातुसम्बन्धः ज्ञायते तर्हि प्रकृते दृश इति धातोः यः लिट् विहितः अस्ति सः वर्तमाने कुतो न तदेव अस्याः पङ्क्तेः अभिप्रायः। कथयति ननु वसन्तदर्श इत्यत्र भूते लडिव वर्तमाने भूते लट् इव वर्तमाने लिट् अपि स्यात् परन्तु तथा न अपेक्षितः अर्थः। अन्यथा तत्र काव्यकृतप्रयोगस्य अर्थनाशः स्यात्। एवं खलु इत्यत आह तिङन्तेति समाधानमुच्यते। तिङन्तवाच्यक्रियायाः प्राधान्यात् तदनुरोधेन गुणभूतक्रियाभ्यः प्रत्ययाः। एवं खलु व्याख्याता कथयति वसन्तदर्श इत्यादौ तिङन्तवाच्या दर्शनादिक्रिया प्रधानम्। तिङन्तवाच्या यत्र क्रियाद्वयं नाम एका क्रिया तिङ्भिन्नपदेन अथवा तिङ्भिन्नप्रत्ययद्वारा काचित् क्रिया बोध्यमाना भवति यथा प्रकृते वसन् इति शत्रुद्वारा तत्र तस्य तिङन्तत्वं नास्ति। तत्र तिङन्ता अपि काचित् क्रिया वर्तते यदि अथवा तिङ्वाच्या क्रिया यदि वर्तते तस्याः क्रियायाः प्राधान्यं भवति इति न्यायः। कथयति वसन्तदर्श इत्यादौ तिङ्वाच्या दर्शनादिक्रिया प्रधानं नाम तस्याः क्रियायाः प्राधान्यं वर्तते। वासादिक्रिया तु दर्शनादिक्रियार्थत्वात् गुणभूता। वासादिक्रिया दर्शनादिक्रियार्थत्वात् नाम दर्शनाय वासः वर्तते। वसन्तदर्श दर्शनादिक्रियार्थं वासक्रिया अस्ति अतः वासक्रिया तत्र गुणभूता नाम गौणा वर्तते इति भावः। अतः तिङ्वाच्यक्रियायाः प्राधान्यं कथयति अतः प्रधानभूतदर्शनक्रियानुसारेण गुणभूतवासादिक्रियावाचिभ्यः एव प्रत्ययाः
कालान्तरेषु विधीयन्ते इत्यर्थः। कस्याः पङ्क्तेः मूले उक्तायाः पङ्क्तेः तिङ्वाच्यक्रियायाः प्राधान्यात् तदुत्तरेण गुणभूतक्रियावाचिभ्यः प्रत्ययाः कालान्तरे भवन्ति इति अपि योजनीयं पङ्क्तेः स्पष्टीकरणाय इति भावः। इति सिद्धान्तः अत्र अवश्यम् अवगन्तव्यः, अन्यथा सूत्रस्य सङ्गतिः अथवा सूत्रस्य प्रयोगः क्व अर्थः कः उदाहरणेषु कथं सङ्गतिः इति न ज्ञायेत। एवं खलु। अग्रे उच्यते भूते लडिति। ततः पूर्वं वसन्तदर्श इति अवगतमेव, व्याख्यात्रा बोधितमेव। अतः वसन् इति तत्र लटि न शङ्कनीयं, तदपि भूते एव इति भावः। एवं किल। तर्हि एवञ्च उषित्वा ददर्श इत्यर्थः। वासं कृतवान्, वासं कृत्वा दृष्टवान् इति अर्थः। इति मया इतोपि सरलतया बोध्यमानम् अस्ति। इदानीम् अत्र शङ्का जायेत, क्त्वा प्रत्ययः कुतः आगतः इति चेत् भूते सा प्रक्रिया सम्पन्ना, तदनन्तरं दृष्टवान् सः, अतः सरलतया व्याख्याता तथा कथयन् अस्ति। एवं खलु। भूते लडिति नाम वसन् इत्यत्र यः लट् सः भूते, लटपि प्रत्ययः एव खलु, अतः तस्य स्थाने यः शत्रुः सः अपि लडेव इति भावः। तदाह अतीतेति। अतीतवासकर्तृकर्तृकं दर्शनम् इत्यर्थः। एवं खलु। कथं विग्रहः? अतीतवासे कर्ता यः, सः कर्ता यस्य दर्शनस्य, एवं परम्परा अस्ति अत्र, परम्परया अर्थः अवगन्तव्यः। अतीतवासे यः कर्ता, सम्यक्, तस्य अतीतवासस्य कर्तुः यः कर्ता, तस्य अतीतवासस्य कर्तुः यः कर्ता, सत्यं, तादृशं दर्शनं प्रकृते। अतीतवासकर्तृकर्तृकं दर्शनम् अर्थः कस्य? वसन्तदर्श इत्यत्र इत्येतस्य। एवं खलु कथयति। सप्तमी विशेषणे बहुव्रीहौ इति ज्ञापकात् व्यधिकरणो बहुव्रीहिः क्व अतीतवासे कर्ता कर्ता यस्य। एवं खलु। आहत्य प्रकृते अन्यपदार्थः कः भवति? दर्शनं भवति। दर्शनम् इति अन्यपदार्थस्य विशेषणमिदं किम्? अतीतवासकर्तृकर्तृकम् इति। एवं खलु। अतः एवं वसन्तदर्श इत्येतस्य अर्थः अत्र ज्ञेयः। अग्रे कथयति। उदाहरणान्तरमाह अन्यदुदाहरणमुच्यते। किं? सोमयाजीति। सोमयाज्यस्य, सोमयाजी अस्य पुत्रो भविता इति अस्ति। तिङन्तं किं? भविता। भिन्नप्रत्ययान्तं किं? सोमयाजिन्, यस्य सोमयाजी इति श्रूयमाणं वर्तते। तत्र अर्थः कः? तद् सोमेन इष्टवान् यः सः सोमयाजी। सोमयाजी इत्यत्र णिनि प्रत्ययः अस्ति, सः भूतार्थे अस्ति, तदेव कथयति अग्रे। करणे इति भूते विहितः, करणे यजः इति भूते विहितः णिनिः इह भविता इति अद्यतनभविष्यल्लुडन्तप्रधानक्रियानुसारम्। अस्तु, करणे यजः इत्यतः आरभ्य अग्रिमे पाठे द्रक्ष्यामः। सोमयाज्यस्य पुत्रः इत्यादि उदाहरणम् अपि आदाय, नाम उदाहरणान्तरम् आदाय अग्रिमपाठे एव चिन्तनं करिष्यामः। अद्यतनपाठः
अत्रैव उपसंह्रियते मङ्गलम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च लकारार्थप्रकरणस्यास्य अष्टम एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।